श्रुतिराज्यविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासिमाय सम्मोहित देवि समास्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः नमो नमस्ते स्फटिका प्रभाय सुश्वेतहारा यशुमङ्गलाय सुपाशहस्ता यशशासनाय जलादिनाथाय नमो नमस्ते। गौरी पद्माशची मेधा सावित्री विजया जया देवसेना सुधा स्वाहा मातरो लोकमातरा त्रिवे पुष्टिदा पुष्टिनात्मकुलदेवता गणेशे गीता वृद्धौ पूजा षोडशा ब्रह्मा मुरारे त्रिपुरान्तकारी भानो शशि भूमिसुतो बुधाश्च गुरो सर्वे ग्रहाशान्तिकरा ध्येयं सदा परिभवभीष्टदोह तीर्थास्पदं शिवविरेचितं शरण्यं भृत्यार्तिहो वरदपाल भवादिपोतौ वन्दे महापुरुषते चरणारविन्दम् वन्दे महापुरुषते चरणारविन्दम्। आकाशात् केशवं प्रतिगच्छति। प्रेम।